श्रीमद्भागवत महापुराणं दशमस्कन्धः पूर्वार्धः अथ प्रथमोऽध्यायः। राजोवाच तचिकामञ्चविस्तारो भवता सोमसूर्ययोः राज्ञां चोभयवंशानां चरितं परमाद्भुतम् यतोऽस्ति धर्मशीलस्य नितरां मुनिसत्तमा तत्राञ्जेनान्यस्य विष्णोर्वीर्याणि संसदः अवतीर्येदोर्वंशे भगवान् भूतभावनः कृतवान्यानि विश्वात्माः विनोवत विस्तरात् निमित्तैरुपगीयमानात् भवोषधात् श्रोत्रमणोभिरामात् कौत्तमश्लोकगुणानुवादात् पुमान् विरज्येत विनापशुद्धात् पितामहा मे समरे मरञ्जयैः देवव्रताद्यातिजनैस्त्रिमिङ्गलैः दुरत्ययं कौरवसैन्यसागरम् कृत्वाकरन् वत्सपदं स्मयत्ववाः द्रौण्यस्तविप्रस्तमिदं मदङ्गम् सन्तानबीजं कुरु पाण्डवानां जुगोपगुंस्यन्तकः दशक्रो आकृष्टमे यः शरणं गतायाः वीर्याणि तस्याखिलदेहवाजाम् अन्तर्पयः घोरशकालरूपैः प्रयच्छतो मृत्युमृतामृतं च मायामनुष्यस्य वदस्व विद्वान् रोहिण्यास्तनयः प्रोक्तो रामः सङ्घर्षणस्त्वया देवक्या गर्भगं बद्धः नो देहान्तरं विना कस्मान्मुकुन्दो भगवान् मृतगृहाग्रजं गतः कौमारं प्रातः सार्धं कृतवान् सात्वतां प्रतिः मृदेव सन्धिमकरां मृतवर्यां केशवः भ्रातरं सावलीर्गं तं मातुरुद्धातदर्हणं देहं मामुषमाश्रित्य कतिवर्षाणि वृष्टिभिः यदुपर्यां सहावाच्छेत् पद्यापगत्य भवन् प्रभोः एतदन्यच्च सर्वं मे मुने भक्तर्मर्हसि सर्वज्ञः श्रद्धानाय विस्तृतं नैषादिदस्सहस्रं यज्ञो न परिवाधते पिबन्तं तन्मुखाम्भोजच्युतहरिकथामृतं सोतोवाच एवं निशम्य भृगुनन्दन साधुवादं वैयाजयेत भगवान् स विष्णुरागं प्रत्यक्ष कृष्णकलिकं कलिकल्मषघ्नं यावत्तमानभटभागवतप्रधानः श्रीसुतोवाच सम्यक् विवसिता बुद्धिस्तवना दर्शितत्तमा वासुदेवकथायां ये यच्चादानीष्टकीर्तिः वासुदेवकथा कृष्णः पुरुषां ते मुनातिः पत्तारं रक्षकं श्रोत्रं दत्तादशलिलं यथा भूमिर्गद्धर्वव्याजैर्याणि शकटाकुलैः आक्रान्ता भूरिभारेण ब्रह्माणं शरणं ययो भूर्भुवस्सुमुखे खिन्नाकृदन्ते करणं युवोः उपस्थितान् विजेतस्मै व्यसनं सम्मोचता ब्रह्मादुर्गथा व्याससहदेवैस्तया सह जगामस्तिरयनहान्तीरं क्षीरमयोनिधे तत्र गत्वा जगन्नाथं देवदेवं पुरुषं पुरुषोक्तेन उपसस्तेजमाहितः गिरन्नपादो गगने समीरिताः निशम्यवेदाश्रितशानुवाचः गाम्भोर्षीं मे कृष्णतामराः पुनः विधीयतामाकृतसेवमाशिरम् पुरेव पुंसामधृतोदराच्छुरो भवद्भिरं श्रेणिदिषूपजन्यतां तयैव दुर्व्याभरणीश्वरेश्वरः सकालशक्त्या क्षमयं चरेद्भुवि वसुदेवगृहे साक्षात् भगवान् पुरुषः निरिष्यते तत्प्रियार्थं सम्भवन्तु सुरस्त्रियः वासुदेवकलानन्दसहस्रवदनस्वराट् अग्रतो भवितो देवो हरेर्प्रियचिकीर्षया विष्णोर्माया भगवती यया सम्मोहितं जगत् आदिष्टा प्रभुरांशेन कार्यार्थेदं भविष्यति श्रीसुतोवाच विद्यादिशानात् प्रजापतिः पतिर्भुवः आश्वासितमहीर्भिः रामपरं ययो शूरसेनो यदुपतिः मथुरामावसन् पुरीम् आतुरात् शूरसेनां च विषयान् मुकुले पुरा राजधानी गतस्ताभूत् सर्वयादवभूभुजाम् मथुरा भगवान् यत्र नित्यं सन्निहितो हरिः तस्यां गतैः चित्सौरिः वसुदेवसुतोऽतः देवक्या सूर्यया सार्धं प्रयाणेन समारोह
समम् प्रयाणपत्रमे तावत्परमतोऽस्मङ्गलम् पतिप्रकरणं तं साभाष्याभाषिनीरवाद अस्यास्तावत्तमो गर्भो हन्तायां महौर्यम् वहसे बुधा यद्यन्तः सकलः पापो भोगानां कुलवासनः भगिनीमन्तमारथः खड्गपाणिकचेद्रयेत् तन्निवक्षितकर्माणं विशंसन् निरपत्रमम् वसुदेवो महाभाग उवाच परिसात्वयन् वसुदेव उवाच श्लाघनीयगुणैशूरैर्भवान् बोधयतस्करः स कथं भगिनीं हन्यात् स्त्रियमुद्वाहपर्वणि प्रत्यर्जन्मवतां लीलतेन सह जायते अद्य वा प्रशतान्ते वा मृत्युर्वेक्रामिणां ध्रुवः देहे पञ्चत्वमापन्ने देहि कर्मानुगोपशः देहान्तरमनुप्राप्य प्राप्तनं त्यजते वपुः इदं श्रेष्ठं प्रतीकेन यथैवेकेन गच्छति यथा गणजलोकैवग्निः कर्मगतिं जनः स्वप्ने यथा पश्यति देहमीदृशम् मनोरथेनाभिनिषिष्टचेतनः दृष्टश्रुताभ्या मनसा विचिन्तयन् प्रपद्यते गतिममृतिमस्मृतिः यतो यतो धावति दैवचोदितम् मनाविकारात्मकमापञ्चसो गुणेषु मायारचितेषु देहसौ प्रपद्यमानः सह तेन जायते ज्योतिर्यथैवोदकपाक्षिलेश्वरः समीररेखानकथं विभाव्यते एवं समायारचितेषु सोपुमान् गुणेशरागानुगतो विमुह्यते तस्मान्नकस्यापिद्रोहमाचरे स तथाविधः आत्मनः स्वेमन्विच्छन्तो सर्वै परतो भयम् एषादमानुजा बाला कृपणा पुत्रिकोपमा हन्तुं नारककल्याणे मां त्वं दीनवत्सलः श्रीशुकोवाच एवं कृतामजन्धेः बोध्यमानो विकारुणः निर्बन्धं तस्य तन्यात्वा विचिन्त्यानकुलुन्दुभिः प्राप्तं दानं प्रतिव्योढमिदं तद्गाङ्गमध्यता प्रत्यर्बुद्धिमता बोध्यो यावद्बुद्धिबलोदयम् यद्यतो न निवर्तेत पराधोऽस्ति देहिनः प्रजाय मृत्यरे पुत्रान् मोचये कृपणामिमां सुता मे यदि जायेन मृत्युरानगृहेत् विपर्ययो वा किं न स्यात् तदर्थादुरत्यया उपस्थितो न करते तद्वृत्तः पुनरापदेत् अग्ने यथादारुवियोगयोगयोः अतिष्ठतोऽन्यन्नविमृतमस्ति एवं निगन्तो न पितुर्विभाव्यः शरीररंसो योगवियोगहेतुः एवं निश्चितमतां यावदात्मविनश्यन् बोधयामास प्रसन्नबलनां बोधोऽनुषं तं निरपत्तमम् मनसा दूयमानेन विहसन्निरमब्रवीत् वसुदेव उवाच नद्यास्ते भयं सौम्ययत्वागाहाजरिणी पुत्रान् समर्पयिष्ये स्यात्तस्ते भयमुत्थितम् श्रीशुक उवाच वसुर्वधान्यमृतेकं तत्वाक्यसारवित् वसुदेवोऽपितं प्रीतः प्रशस्तं प्राविणद्रहम् अथ काल उपागते देवकी सर्वदेवता पुत्रान् विशुलेतार्थौ कन्यां जीवानुवत्सरम् कीर्तिमन्तं प्रथमजं तं जायामनयन्तिः अर्पयामास कृच्छ्रेण सोमृतादिति विह्वलः साधूनां विदुरां किमपेक्षिता किमकार्यं कदलीयानां दृष्ट्वा समर्थं दक्षोरे सत्ये चैकव्यवस्थितम् कंसस्तुष्टमनाराजन्नहतन्निरमब्रवीत् प्रतियागकुमारोऽयं न यस्यादस्ति मे भयम् अष्टमादिवयोर्गर्भां मृत्युर्मे विहितः क्रिया अथेति सुतमादाययापानकवृन्दिभिः नाभ्यनन्दतद्वाक्यमहतो विदितात्मनः नन्दाढ्याये प्रजे गोपायाश्चालीषां नयोषितः कृष्णयो वसुदेवाद्यादेवत्याद्यायतुस्त्रियः सर्वे वै देवताप्राया उभयोरविभाजत यातयो पन्तसुहृदो ये च कंसमनुवृताः एतत्कंसाय भगवान् सञ्जः ये किनागतः भूमे पारायमानानां
प्रायशो भुवे आत्मानमिह सञ्जातं जानन्दात् विष्णुना हतम् आसुरं कालने निर्निगमिः संव्यरुध्यता उग्रसेनं कपितरं युगभोजान्तकाधिपम् स्वयं निगद्य बुभुजे शुक्रसेनान् महाबलः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे श्रीकृष्णावतारो वक्रमे प्रथमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः जीवनस्मरणं गोविन्दा गोविन्दा द्वितीयोऽध्यायः श्रीशुक उवाच प्रणम्मकथानोरक्षणावर्तमहाशनैः पुष्टिकानिष्कद्विविधपूतनाकेतकेतुतेः अन्येष्टासुरभूपाले बाणभौमारिभिर्युतः यजोनां कथनं चक्रे भीमागतसंशयः एकेनिदानमुनिषुः कुरुपञ्चालके गयान् शाल्वान् विदर्भान् विदर्भान् कोसलानपि एकैकमलरुन्धानाज्ञातयः पर्युपासते हलेषु सत्सुभालेषु देवत्याौग्रसेनिना सत्तमो वीर्णवं धामयमनन्दं प्रदक्षिणे गर्भो बभूवदेवत्याशोको दक्षणः भगवानपि विश्वात्मा विदित्वा कंसजं भयम् यजोनां विजनाथानां योगमायां समादिशत गच्छते विव्रतं भद्रे गोपगोपिलङ्कृतम् रोहिणी वसुदेवस्य भार्यास्ते नन्दगोकुले अन्याश्च कंसविद्युन्नापितरेषु वसन्तिः देवत्याजकरे गर्भं स्वेधान्नं धाममामनम् अतत्सन्निष्कृत्य रोहिण्या उदरे सन्निवेशय अथानमं सभागेन देवत्या पुत्रतां शुभे प्राप्स्यामि त्वं यशोदायां नन्दपत्न्यां भविष्यसि अर्चिष्यन्ति मनुष्याः मां सर्वकामोपदेश्वरीम् भूगोपहारविधिः सर्वकामवरप्रदा नामधेयानि कुर्वन्ति स्थानानि जनका भुवि दुर्गेति भद्रकालेति विजया वैष्णवीति च कुमुदा चन्द्रिका कृष्णा माधवी कन्यकेति च माया नारायणी शानी नारदेत्यम्बिकेति च गर्भसङ्कर्षणार्थं मे प्राहसङ्कर्षणं भुवि रामेति लोकरमणां बलवदुच्छयात् सन्निष्टैवं भगवता तथेष्टोऽपि तद्वचः प्रजयज्ञमयज्ञम्यकान्तता तत्प्रसादरोत् गर्भे प्रणीते देवत्या रोहिणीं योगनिद्रया अहोनिस्संसितो गर्भैः घोरापि चक्रुषुः भगवानपि विश्वात्मा भक्तानां भयङ्करः आदिवेदान्तभागेन महानकदुन्दुभेः अभिभ्रन्मोषं धामभ्राजमानो यथारयः दुराजलोदुर्घर्षो भूतानां गम्बभूमः ततो जगन्मङ्गलवक्षतांशं समाहितं शूरसेन देवी न धारसर्वात्मकमात्मभूतं कायकायकानन्दकरं मनस्तः सा देवकी सर्वजगन्निवासनिवासभूतानि कलामरेषे भोगेन्द्रदेहे निशिते वरुद्धा सरस्वती ज्ञानकले यथासते कामेशकं च प्रभयाजितान्तराम् विरोचयन्ति भवनं सुनिस्मिता आहेय मे प्राणहरो हरिर्गुहा ध्रुवं श्रितो यन्नपुरेयमीदृशे विमद्य तस्मिन् करणीयमाशु मे यदर्थतं द्रोणमिहन्ति विक्रमम् स्त्रिया चतुर्भुर्मत्यावधोऽयं यशश्रियं हन्त्यमकालमायुः स एष देवं खलु सम्परेतो वर्तेत योग्यन्तनिशंसितेन देहे मृते तं मनुजाशमन्ति तन्तातमोऽभ्यन्तनमादिनाधुरम् इति घोरतमारावाचन्निवृत्तस्वयं प्रभुः आर्ते प्रतीक्षंस्तद्गन्म हरेर्वीरानुबन्धकृत आसीनस्संविधिस्तर्थं कुञ्जानः पर्यटन्महे चिन्तयानो ऋषिकेशमपश्यत्तन्मयं जगत् ब्रह्माभवश्च तत्प्रीत्यमुनिभिर्नारदादिभिः देवेशानुकरे साकं येभिर्विषणमेडयन् सत्यव्रतं सत्यपरं च सत्यं सत्यस्य योनिं निहगन्धसत्ये सत्यस्य सत्यमृतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः एकादनौ सोऽतिफलस्ति मूलः ततो रसः पञ्चविंशः
विचषणात्मा सप्तगतपिपटो नवाक्षो दशच्छदीपिजम्भोऽध्यादिवृक्षः तमेतदेवासदप्रसूतिः तं सन्निधानं तमनुग्रहश्च तन्मायया सम्पतचेतसस्त्वां पश्यन्ति नानानविपश्चितो ये विभर्षिलोकान्यप्रबोध आत्मा क्षेमाय लोकस्य चराचरस्य सत्त्वोपन्नानि सुखावहानि तथामभद्राणि मुमुर्खलानां तय्यम्बुजाक्षा किल सत्त्वधाम्नीं समाधिना वेशितचेतसैके त्वद्वादबोधेन मनकृतेन कुर्वन्ति गोगच्छपदं भवाद्यं स्वयं समुत्तेजस्तरं ह्युमन् भवानवं भीममदभ्यसौहृदाः भगवत्पदाम्भोरहणावपद्यते विधाय याथासदनुग्रहो भवान् प्रेम्येरविन्दाक्षविमुक्तमानिनः त्वय्यस्तभावं शन्यस्तभावात् विशुद्धबुद्धयः आरभ्य गच्छेन परं पदं गतः पदन्त्यतो नानुतयुष्मदन्धयः तथानते माधवतावता क्वचित् पश्यन्ति मार्गावैबद्धसौहृदाः त्वया विमुक्ता विचरन्ति निर्भया विनायकानीकमबोधसु प्रभो सत्त्वं विशुद्धं श्रेयते भवांश्चितो शरीरिणां श्रेय उपायनं बभुः वेदक्रियायोगपयसमाधिभिः समानरं येन जनस्तमीहते सत्त्वं योद्धातरितं निजं भवेत् विज्ञानमज्ञानभिलापमार्जनं गुणप्रकाशेन मीयते भवान् प्रकाशते यस्य च येन वा गुणः नामरूपे गुणजन्मकर्मभिः निरूपितव्ये तव तस्याक्षिणः मनोगताभ्यामनुमेयवर्धनो देवक्रियायां प्रतीयन्त्यथाभिः षण्मन्त्रणं संश्रयेश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ये क्रियासु यच्चरणारविन्दयोः आविष्टचेता न भवाय कल्पते दिष्ट्या हरेस्या भवतः पदो भुवो भारोपनीतस्तव जन्मनेषुतुः दिष्ट्यान्तिकां तत्फलकेषु शोभनैः रक्षामकान्यां च तवानुकम्पिता न ते भवस्येष भवस्य कारणम् विना विनोदं फलतर्जयामहे भवो निरोधस्थितिरप्यविद्यया कृतायतस्त्वय्यभयाश्रयात्मनि वत्स्याश्रगच्छ प्रतिसिंहवराहसंः राजन्यविप्रविवृदेशयुगाधारः सम्पादनस्त्रिभुवनं च यथाधुमेश वानं भुवो हरयतोत्तमवदन्ते दिव्यामदे कुक्षिगतः परं पुमान् अंशेन साक्षात् भगवान् भवायनः आभोद्वयं भोजपदे मुमोषोः भोक्तायदूनां भवितातवात्मजः श्रीशुकौवाच इत्यभिस्तूयपुरुषं इन्द्रो अमितं यथा ब्रह्मेशानो पुरोधायते वाप्यतिर्विवम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे भगवद्विष्णोर्ब्रह्मादिकृतस्तुतिर्नाम द्वितीयोऽध्यायः।